अथ श्रीभूतनाथगीतासु पञ्चमोऽध्यायः। सूत उवाच नमस्कृत्य पुनर्देवं मणिकण्ठं जगद्गुरुं पप्रच्छ नृपशार्दूल भक्त्या परमया मुदा। राजोवाच कर्माणि कतिसङ्ख्यानि ह्यथवा तद्विधानि च वदतन्नाशनोपायम् अपि मां वारिजेक्षण। भगवानुवाच कर्माणि द्विधे मुख्ये प्रारब्धं सञ्चितं त्विति नश्यत्यनुभवान्नूनं प्रारब्धं तद्विना न तु अपरं नाशमाप्नोति लीने ब्रह्मणि मानसे। स्थूलं सूक्ष्मं कारणं चेत्येवं गात्रत्रयं विभो वर्तते खलु जन्तूनां तेभ्यः स्थूलं तु सर्वदा दृश्यते जन्तवो राजन् निद्रायां सूक्ष्मवर्ष्मणि स्वप्नं पश्यन्त्यविद्धित्वं कारणं कर्मणायुतं सञ्चितोऽख्यानहृदये चञ्चले तिष्ठति प्रभो। प्रारब्धनाशे मरणं भवत्यखिलदेहिनां कारणं चापि सूक्ष्मं तु न विनश्यति भूपते। तस्माद्भवन्ति जन्तूनां जन्मानि च पुनः पुनः अदृश्यं स्थूलमेकं च मृत्युकाले तु देहिनां। जायते कर्मणा राजन् गौरवाच्च कळेबरं सूक्ष्मकारणदेहाभ्यां तस्मिन् जीवो प्रविश्य च नाकं वा निरयं वापि गत्वा कर्मानुसारतः तत्रेश्वरस्य विधिना फलं भुक्त्वा च कर्मणः तदन्ते स्थूलदेहं च जीवस्यापि विनश्यति। सूक्ष्मकारणसंयुक्तः पुनर्जीवोऽपि सत्वरं मृगाङ्कमण्डलं प्राप्य भूमौ पतति जीवनं पुनश्च सस्यरूपेण जायते स नृपोत्तम। तत्सस्यभक्षकानां तु जन्तूनां च कळेबरे भूत्वा शोणितशुक्ले च पुनर्जन्म च भूतले कर्मानुसारतो राजन् जीवस्य भवति ध्रुवम्। सिन्धोस्तोयान्यथा राजन् दीननाथस्य तेजसा भूत्वा वलाहको भूमौ वृष्ट्वा तु पुनरर्णवम् तानि तोयानि गच्छन्ति तथा जन्मानि भूतले जन्तूनां कर्मसूर्यस्य तेजसा च मुहुर्मुहुः भवन्ति नृपशार्दूल किं भूयः श्रोतुमिच्छसि। सूत उवाच भगवद्वचनं श्रुत्वा पुनः पप्रच्छ तं नृप। राजोवाच कृतानि यानि कर्माणि मानवैरिह भूतले तानि सर्वाणि भुज्यन्ते परलोके तु तैरिति। त्वयोक्तं सर्वभूतेश तथा चेत् सञ्चितान्यपि कथं भवन्ति मर्त्यानां वद वारिजलोचन। श्रीभगवानुवाच त्रिविधैः करणैरेके मात्रायां भुवि मानवाः यानि कर्माणि कुर्वन्ति तानि कर्माणि ते नघ भोक्तुं च न क्षमा जन्मे लक्ष्येणापि जनेश्वर। कारणं स्थूलदेहस्य जन्तूनां च जगत्पतिः तेभ्यः कोड्यंशमात्रं च कर्मेभ्यो धरणीपते संयोज्यानुभवार्थं वै ददाति विभुरव्ययः तच्छेषलेशम् एवापि प्रारब्धं कर्म उच्यते। ईशाज्ञया च तद्भोक्तुं जायते भुवि जन्तवः शेषाणि सञ्चितान्याहुः कर्माणि धरणीपते। श्रद्धया शृणु राजेन्द्र पुनश्च प्रवदाम्यहं परे ब्रह्मणि चित्तं तु युज्यते यदि साम्प्रतं सञ्चितान्यपि नश्यन्ति जन्मानि च तथा विभो कथं तिष्ठन्ति तरवो मूलानां निधने सति। प्रारब्धम् अनुभोक्तव्यम् ईशाज्ञा केन लङ्घ्यते कुर्वन्तु वेत्तुं सूरीन्द्राः ब्रह्मदेहस्य रक्षणं तदभावे कथं कार्यं भविष्यति धरापते। धर्मार्थकाममोक्षाणां
कारणं तु कळेबरं गात्रस्य रक्षणं कार्यं तस्माद्राजकुलोत्तम विनश्यत्येकदा देहः ज्ञायते न कदेति च को दोषश्चेति मा चिन्तां कुरु पार्थिवसत्तम शरीरं न तु भोगार्थं साक्षात् तत्त्वस्य चिन्तनं कर्तुं चेति विभो मत्वा कुरु देहस्य रक्षणं यस्य चित्ते तु वैराग्यं गुरुभक्तिश्शमोदमः वर्तन्ते सोऽधिकारी स्यात् साक्षात् तत्त्वस्य चिन्तने त्याज्यास्त्वया चाष्टरागाः क्रमशोधरणीपते तत्सु साध्यं तु भवति भक्त्या मयि महामते अशक्तः स प्रयत्नेनाप्यभक्तो भवति ध्रुवं सोऽष्टरागेषु पतति शास्त्रज्ञोऽपि न संशयः मत्कारुण्येनाष्टरागं यो मुञ्चति शनैः शनैः स पश्यति च मां साक्षात् निर्गुणत्वेन भूपते तदा मयि महाभाग तस्य चित्तं लयिष्यति स चाहं च तदा राजन् एको भवति निश्चयम् आनन्ददं विना चान्यत् तत्र नास्ति महामते इति श्रीब्रह्माण्डपुराणे श्रीभूतनाथ उपाख्याने श्रीभूतनाथगीतासु कर्मविभागयोगो नाम 5मोऽध्यायः।